गुष्यते यस्य नगरे रङ्गयात्रादिने दिने तमहं शिरसा वन्दे राजानं कुलशेखरम्। वन्दे मुकुन्दमरविन्ददलायताक्षम् कुन्देन्दुशङ्खदशनं शिशुगोपवेशम् इन्द्रादिदेवगणवन्दितपादपीठम् वृन्दावनालयमहं वसुदेवसूनम्। श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठनकोविदेति नाथेति नागशयनेति जगन्निवासेति आलापनं प्रतिपदम् कुरु मां मुकुन्द। जयतु जयतु देवो देवकीनन्दनोऽयं जयतु जयतु कृष्णो वृष्णिवंशप्रदीपः जयतु जयतु मेघश्यामलकोमलाङ्गो जयतु जयतु पृथ्वी भारनाशो मुकुन्दः। मुकुन्दमूर्ध्ना प्रणिपत्य याचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतिस्त्वच्चरणारविन्दे भवे भवे मेस्तु भवत्प्रसादात्। नाहं वन्दे तव चरणयोर्द्वन्द्वमद्वन्द्वहेतोः कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुम्। रम्या रामा मृदुतनुलता नन्दनेनापि रन्तुम् भावे भावे हृदय भवने भावयेयं भवन्तम्। नास्था धर्मे नवसुनिचये नैव कामोपभोगे यद्यद्भाव्यं भवतु भगवन् पूर्वकर्मानुरूपम्। एतत्प्रार्थ्यं मम बहुमतं जन्म जन्मान्तरेऽपि त्वत्पादाम्भोरुहयुगगता निश्चला भक्तिरस्तु। दिवि वा भुवि वा ममास्तु वासो नरके वा नरकान्तकप्रकामम्। अवधीरित शारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि। कृष्ण त्वदीयपदपङ्कजपञ्जरान्तः अद्यैव मे विशतु मानसराजहंसः। प्राणप्रयाणसमये कफवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते। चिन्तयामि हरिमेव सन्ततम् मन्दमन्दहसिताननाम्बुजम् नन्दगोपतनयं परात्परम् नारदादिमुनिवृन्दवन्दितम्। सरसिजनयने शशङ्खचक्रे मुरभिमाविरमस्वचित्तरन्तुम्। सुखकरमपरं न जातु जाने हरिचरणस्मरणामृतेन तुल्यम्। माभिर्मन्दमनो विचिन्त्य बहुधा
यामीश्चिरं यातनाः नामीनः प्रभवन्ति पापरिपवः स्वामी ननु श्रीधरः आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणम् लोकस्य व्यसनापनोदनकरो दासस्य किं न क्षमः भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृकलत्रत्राणभारार्दितानां विषमविषयतो ये मज्जतामप्लवानां भवतु शरणमेको विष्णुपोतो नराणाम् भवजलधिमगाधं दुस्तरं निस्तरेयं कथमहमिति चेतो मास्मगाः कातरत्वं सरसिजदृशिदेवे तावती भक्तिरेका नरकभिनिषन्ना तारयिष्यत्यवश्यम् तृष्णातो ये मदनपवनोद्धूतमोहोर्विमाले दारावर्ते तनयसहज ग्राहसङ्गाकुले च संसाराख्ये महति जलधौ मज्जतां न स्त्रीधामन् पादाम्बोजे वरद भवतो भक्तिनावं प्रयच्छ माद्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे माश्रौषं श्राव्यबन्धं तव चरितमपास्यान्यदाख्यानजातम् मास्मार्षं माधव त्वामपि भुवनपते चेतसापह्नुवाणां मा भुवं त्वत्सपर्या व्यतिकररहितो जन्म जन्मान्तरेऽपि वात्सल्यादभयप्रदानसमयात् आर्तार्तिनिर्वापणात् औदार्यात् अघशोषणात् अगणित श्रेयः पदः प्रापणात् सेव्यः श्रीपतिरेक एव सततं सन्त्यत्र षट्साक्षिणः प्रह्लादश्च विभीषणश्च करिराट् पाञ्चाल्यहल्या ध्रुवः जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरम् पाणिद्वन्द्वसमर्चयाच्युतकथा श्रोत्रद्वयत्वं शृणु कृष्णं लोकय लोचनद्वयहरेर्गच्छाङ्घ्रियुग्मालयम् जिघ्रघ्राणमुकुन्दपादतुलसीं मूर्धन्नमाधोक्षजम् हे लोकाश्रुतप्रसूतिमरणव्याधेश्चिकित्सामिमाम् योगज्ञाः समुदाहरन्ति मुनयो यां याज्ञवल्क्यादयः अन्तर्ज्योतिरमेयमेकममृतं कृष्णाख्यमापीयताम् तत्पीतं परमौषधं वितनुते निर्वाणमात्यन्तिकम् हे मर्त्याः परमं हितं शृणुतवो वक्ष्यामि संक्षेपतः संसारार्णवमापदूर्मि बहुलं सम्यक् प्रविश्य स्थिताः
नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुम् मन्त्रं सप्रणवं प्रणामसहितं प्रावर्तयध्वं मुहुः पृथ्वीरेणुरनुः पयांसि कणिका फल्गुस्फुलिङ्गो लघुः तेजो निःश्वसनं मरुत्तनुतरं रन्ध्रं सुसूक्ष्मं नभः क्षुद्रारुद्रपितामहः प्रभृतयः कीटाः समस्तासुराः दृष्टे यत्र स तावको विजयते भूमावधूतावधिः बद्धेनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेन उद्गीर्णबाष्पाम्बुना नित्यं त्वच्चरणारविन्दयुगल ध्यानामृतास्वादिनाम् अस्माकं सरसीरुहाक्ष सततं सम्पद्यतां जीवितम् हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्रकरुणा पारीण हे माधव हे रामानुज हे जगत्त्रयगुरो हे पुण्डरीकाक्ष मां हे गोपीजननाथ पालय परम् जानामि न त्वां विना भक्तापाय भुजङ्गगारुडमणिः त्रैलोक्यरक्षामणिः गोपीलोचनचातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणिरुक्मिणी घनकुच द्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः शत्रुच्छेदैकमन्त्रं सकलमुपनिषद् वाक्यसम्पूज्यमन्त्रम् संसारोत्तारमन्त्रं समुपचिततमः सङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रं व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रं जप जप सततं जन्मसाफल्यमन्त्रम् व्यामोहप्रशमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधं त्रिभुवनी सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधं भवभयप्रध्वंसनैकौषधम् श्रेयः प्राप्तिकरौषधं पिब मनः श्रीकृष्णदिव्यौषधम् आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम् मेदच्छेदफलानि पूर्तविधयः सर्वे हुतं भस्मणि तीर्थानामवगाहनानि च गजस्नानं विना यत्पद
द्वन्द्वाम्भोरुहसंस्मृतिर्विजयते देवः स नारायणः श्रीमन्नाम प्रोच्य नारायणाख्यम् केन प्रापुर्वाञ्छितं पापिनोऽपि हानः पूर्वं वाक्प्रवृत्ता न तस्मिन् तेन प्राप्तं गर्भवासाधिदुःखम् मज्जन्मनः फलमिदं मधुकैटभारे मत्प्रार्थनीयमदनुग्रहयेष एव त्वद्भृत्य परिचारकभृत्य भृत्यस्य भृत्य इति मां स्मर लोकनाथ नाथेन पुरुषोत्तमे त्रिजगताम् एकाधिपे चेतसा सेव्ये स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति यं कञ्चित् पुरुषाधमं कतिपय ग्रामेशमल्पार्थदम् सेवायै मृगयामहे नरमहो मूढावराका वयम् मदनपरिहरस्थितिं मदीये मनसि मुकुन्दपदारविन्दधाम्नि हरनयनकृशानुना कृशोऽसि स्मरसि न चक्रपराक्रमं मुरारेः तत्त्वं ब्रुवाणानि परं परस्मात् मधुक्षरन्तीव सतां फलानि प्रावर्तय प्राञ्जलिरस्मि जिह्वे नामानि नारायणगोचराणि इदं शरीरं परिणामपेशलम् पतत्यवश्यं श्लथसन्धिजर्जरम् किमौषधैः क्लिश्यसि मूढदुर्मते निरामयं कृष्णरसायनं पिब दारावाराकरवरसुता ते तनूजो विरिञ्चिः स्तोता वेदस्तव सुरगणो भृत्यवर्गः प्रसादः मुक्तिर्माया जगदविकलं तावकी देवकी ते माता मित्रं बलरिपुसुतः त्वय्यतोऽन्यन्यजाने कृष्णो रक्षतु नो जगत्त्रयगुरुः कृष्णं नमस्याम्यहम् कृष्णे नामरशत्रवो विनिहताः कृष्णाय तस्मै नमः कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णे तिष्ठति सर्वमेतदखिलम् हे कृष्ण रक्षस्व माम् तत्त्वं प्रसीद भगवन् कुरु मय्यनाथे विष्णो कृपां परमकारुणिकः किल त्वं संसारसागरनिमग्नमनन्तदीनम् उद्धर्तुमर्हसि हरेः पुरुषोत्तमोऽसि नमामि नारायणपादपङ्कजम् करोमि नारायणपूजनं सदा वदामि नारायण नाम निर्मलं स्मरामि नारायण तत्त्वमव्ययम् अनन्तवैकुण्ठमुकुन्द कृष्ण गोविन्द दामोदर माधवेति
वक्तुं समर्थोऽपि न वक्ति कश्चित् अहो जनानां व्यसनाभिमुख्यम् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि क्षीरसागरतरङ्गशीकरा सारतारहितचारुमूर्तये भोगिभोगशयनीयशायिने माधवाय मधुविद्विषे नमः अयाच्यमक्रेयमयातयामम् अपाच्यमक्षय्यमदुर्भरं मे अस्त्येव पाथेयमितः प्रयाणे श्रीकृष्णनामामृतभागधेयम् यस्य प्रियौ श्रुतधरौ कविलोकवीरौ मित्रे द्विजन्मवरपद्मशरावभूतां तेनाम्बुजाक्षचरणाम्बुजषट्पदेन राज्ञा कृता कृतिरियं कुलशेखरेण